joining us. Happy Kartika Purnima. We will get started directly with the puja. So those of you who would like to join us during the chanting, please keep your books and copies ready. पृथ्वी त्वया तथा लोका देवी त्वं विष्णुनामया त्वं जदारय मां देवी पवित्रं कुरु च आसनम् पवित्र पवित्रो वा सर्वावस्थावगतो विप यस्मरेत् पुण्डरीकाक्षं सबाह्य अभ्यंतर शुचिः शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ओम श्री महागणपतये नमः प्रणव देवी सरस्वती वाजे विर्वाजिनीवती धीनाम वित्रवतु ओम महासरस्वती नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः ओम श्री चिन्मय सद्गुरवे नमः निधये सर्वविद्यानां विषये भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ओम श्री दक्षिणामूर्तये नमः आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुर्वे घण्टारवं तत्र देवता ह्यानलाञ्चनम् कलशपूजा ओम कलशस् कलशस्य मुखे विष्णु कंठे रुद्रसमाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्थिताः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धराः ऋग्वेदोत यजुर्वेदः साम वेदो ह्यथर्वणः अंगैश्च सहिता सर्वे कलशाम्बुसमाश्रिताः आयान्तु देव पूजार्थत्तुरितक्षयकारकाः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु आत्मपूजा देवो देवालय प्रोक्तो जीवो ब्रह्म सनातनः त्वजेत् अज्ञान निर्माल्यं सोहं भावेन पूजयेत् पूजा कृष्ण गणपति पूजा ओम तदेव लग्नम सुदिनम तदेव ममोपाद समस्त द्वितक्षयद्वार श्री परमेश्वर प्रीत्यर्थम तदेव लग्नम सुदिनम तदेव ताराबलम चंद्रबलम तदेव विद्याबलम दैवबलम तदेव लक्ष्मीपते ते अंग्रियगम स्मरामि करिष्यमानस्य कर्मणः करिष्यमानस्य कर्मणः आदो श्री निर्विघ्नेन परिसमाप्यर्थम् आदौ श्री महागणपतिं पूजां वयं करिष्यामः ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनां उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रुण्वन्नूतभिः सीदसादनम् ॐ श्री महागणपतये नमः ओम श्री महागणपते नमः आवाहयामि ओम श्री महागणपतये नमः रत्नसिंहासनं समर्पयामि ओम श्री महागणपते नमः पादयोः पाद्यं समर्पयामि ओके ओम श्री महागणपते नमः पाद्यं समर्पयामि ओम श्री महागणपते नमः हस्तयोः अर्घ्यं समर्पयामि ओम श्री महागणपते नमः मुखे आचमनीयं समर्पयामि ओम श्री महागणपतये नमः स्नपयामि
ओम्मा पोहिष्ठाम यो भुवस्थान ऊर्जे तदातन महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उशतीर्व मातरः तस्मा अरंगमाम वो यस्य क्षयाय जिन्वत आपो जनयता जनः पूरी माय सलिला नितक्षद्येकपति द्विपति सा चतुष्पति अष्टापदी नवपदी बभूवुषी सहस्रा अक्षरा परमी व्योमन. We will now do the Ganapati Adarshvisham for the Abhishekam. Om Bhadram Karne Bhishrunuyama Devaha Bhadram Pashye Maksha Bhirya Jatraha Sthirairangai Istushto Vagam Sastano Bhihi Vyashema Deva Hitayadayuho Swastina Indro Vriddhashtavaha Swastina Pusha Vishwavedaha स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति शांति शांतिः ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति त्वं जगदिदं सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादीं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः नितृगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रतं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमच्युतं आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टो वागंसस्तनोभिः व्यशेम देवहितंयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः. ॐ श्री महागणपते नमः. स्नानं समर्प
समर्पयामि। ओम श्री महागणपतये नमः। वस्त्रयुग्मं समर्पयामि। ओम श्री महागणपतये नमः। उपवीत आभरणं समर्पयामि। ओम श्री महागणपते नमः। दिव्य परिमल गंधान धारयामि। दद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीगं सर्वभूतानां तामिहोपप्पये श्रियं। ओम श्री महागणपते नमः। कुंकुमं समर्पयामि। ओम श्री महागणपते नमः। अलंकारार्थे अक्षतां समर्पयामि। ओम श्री महागणपते नमः। पुष्पं समर्पयामि। पुष्पैः सुपूजयामि। रेडी। ओम सुमुखाय नमः। ओम एकदंताय नमः। ओम कपिलाय नमः। ओम गजकर्णकाय नमः। ओम लंबोदराय नमः। ओम विकटाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। ओम धूम्रकेतवे नमः। ओम गणाध्यक्षाय नमः। ओम भालचंद्राय नमः। ओम गजाननाय नमः। ओम वक्रतुंडाय नमः। ओम शूर्पकर्णाय नमः। ओम हेरंबाय नमः। ओम स्कंदपूर्वजाय नमः। ओम श्री महागणपतये नमः। पुष्पैः सि अर्चयामि। अर्चनं समर्पयामि। ओम दशांगं गुंगुलं धूपं सुगंधं सुमनोहरं आग्रेयः सर्वदेवानां धूपोयं प्रतिगृह्यतां। ओम श्री महागणपते नमः। धूपमाग्रापयामि। साध्यं त्रिवर्ति संयुक्तं वन्निनायोजितं मया गृहाण मंगलं दीपं त्रैलोक्यतिमिरापहं। ओम श्री महागणपते नमः। धूपं संदर्शयामि। नैवेद्यम् ओम भूर्भुवस्वः तत्सदृवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। देवसवितः प्रसुवः। सत्यं त्वत्तेन प्रशिञ्चामि। अमृतं भवतु अमृतोपसर्वणि स्पस्तरमसि स्वाहा। ओम प्राणाय स्वाहा। ओम उपानाय स्वाहा। ओम यानाय स्वाहा। ओम उदानाय स्वाहा। ओम समानाय स्वाहा। ओम ब्रह्मणे स्वाहा। ओम श्री महागणपते नमः। कदलीफलं निवेदयामि। खंडद्वयं नारिकेल खंडद्वयं समर्पयामि। कर्पूरतांबूलं समर्पयामि। पूगीफलसमायुक्तं नागवल्लीतलैर्युतं कर्पूरचूर्णसंयुक्तं तांबूलं प्रतिगृह्यतां। ओम श्री महागणपते नमः। दिव्यकर्पूरतांबूलं समर्पयामि। आचमनीयं समर्पया पुनराचमनीयं समर्पयामि। This one doesn't burn. Need to be careful, I think. Om namo vratapataye namo ganapataye namo pramatapataye namaste astu lambodaraya ekadantaya vigna vinashne shivasadaya shri varada murtaye namo namaha. Om shri maha ganapataye namaha. Vedokta मंत्रनीराजनं समर्पयामि। ओम हरा। आई होप यू कैन सी द मंगलनीराजनं शोइंग इट टू द कैमरा इन कोविड एरा।
Please take the blessings of Mahaganapati. Om Yopam Pushpam Veda Pushpavan Prajavan Pushman Bhavati Chandramava Apam Pushpam Pushpavan Prajavan Pushman Bhavati Yaevam Veda Yopam Ayatanam Veda Ayatanavan Bhavati Om Shri Mahaganapati Namaha Vedokta Mantra Pushpam Samarpayami Swarna Pushpam Samarpayami Samasta Upacharan Samarpayami Om Hara. So we finished the Ganapati Puja. So we will start with the Bhagavan Shiva's Shiva Puja. So we start with the Sankalpa. So as in Chinmaya, typically we do the Sankalpa as a group Sankalpa. So everybody can participate. So we will do it in lead follow. So you can all please chant after me. If you know your Gotra, your Nakshatra, and the names of your family members, you can be prepared. I'll briefly pause in between and you can invoke them at that time, just as I would be doing it for myself and all of us would be doing right here. So can I request Shiva to be my voice back? Shiva, unmute yourself and you can be my voice back for the Sankalpa. So this is very interesting this time. Many of you may know this time the solar and the lunar Kartika Masas are coming at the same time. And this time Purnima is also on the Kritika Nakshatra, which is even more kind of special. So it's almost like it happens very rarely. So I think this is kind of Kartika Puja for whether you're Tamil, Malayalam, Kannada or Telugu, it's the same day at least for us. Okay, so we will do Sankalpa for both the Sauramana and the Chandramana Sampradayas. Om Mamo Pata. Om Mamo Pata. Samasta. Samasta. Durita. Durita. Shayadwara. Shayadwara. Shri Parameshwara. Shri Parameshwara. Prityartham. Prityartham. Shri Chinmaya. Shri Chinmaya. Somanatha. Somanatha. Swami Prityartham. Swami Prityartham. Shubheshobane. Shubheshobane. Muhurte. Muhurte. Adya Brahmana. Adya Brahmana. Vitiya Pararde. Vitiya Pararde. Shweta Varaha. Shweta Varaha. Kalpe. Kalpe. Vaivasvata. Vaivasvata. Manvantare. Manvantare. Ashta. Ashta. Vimshatitame. Vimshatitame. Kaliyuge. Kaliyuge. Pratame Pade. Pratame Pade. Raunchadvipe. Raunchadvipe. Ramanaka Varshe. Ramanaka Varshe. Utirthakande. Utirthakande. Meroho. Meroho. Paschime Parshwe. Paschime Parshwe. Chakabde. Chakabde. Asmin Vartamane. Asmin Vartamane. Yavaharike. Yavaharike. Prabhavadi. Prabhavadi. Yashti. Shashti. Samvatsaranam Madhye. Samvatsaranam Madhye. Shri. Shri. Sharvari Nama. Sharvari Nama. Samvatsare. Samvatsare. Dakshina Yane. Dakshina Yane. Sharad Ritau. Sharad Ritau. Vrichika Mase. Vrichika Mase. Chandramana. Chandramana. Kartika Mase. Kartika Mase. Shukla Pakshe. Shukla Pakshe. Paurnamasyam. Paurnamasyam. Shubatitau. Shubatitau. Vasaraha. Vasaraha. Vasarastu. Vasarastu. Khanu Vasara. Khanu Vasara. Yuktayam. Yuktayam. Kritika Nakshatra. Kritika Nakshatra. Yuktayam. Yuktayam. Shubayoga. Shubayoga. Shubakarana. Shubakarana. Evam Guna. Evam Guna. Visheshena. Visheshena. Vishishtayam. Vishishtayam. Asyam. Asyam. Paurnamasyam. Paurnamasyam. Punyakale. Punyakale. Punyatitau. Punyatitau. Now you can all mentally take your Gotra, Nakshatra and your names. If you do not know that is fine. Just invoke the names of your family members and whoever you would wish to be blessed by Bhagavan.
अस्य अस्य सहकुटुम्बस्य सहकुटुम्बस्य क्षेम क्षेम धैर्य धैर्य वीर्य विजय वीर्य विजय आयुः आरोग्य आयुः आरोग्य ऐश्वर्य अभय ऐश्वर्यानाम अभय ऐश्वर्यानाम अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् समस्त समस्त मंगल मंगल अवाप्यर्थम् अवाप्यर्थम् चतुर्विध चतुर्विध फलपुरुषार्थ फलपुरुषार्थ सिद्ध्यर्थम् सिद्ध्यर्थम् श्री सद्गुरु श्री सद्गुरु प्रसादेन प्रसादेन ज्ञान सिद्ध्यर्थम् ज्ञान सिद्ध्यर्थम् प्रातः काले श्री रुद्र जप अभिषेक अभिषेक सूत्रपारायण सूत्रपारायण अष्टोत्तर अष्टोत्तर शतनामावली शतनामावली सहित सहित षोडश षोडश उपचार उपचार पूजा पूजा वयं करिष्यामः वयं करिष्यामः सो वी शैल नाउ स्टार्ट Bhagavan Shiva's Abhisheka. So we are fortunate to have a number of people who will be leading the chanting. So it will be done one at a time by different people. So we request you to also join at your own houses if you know the mantras. Otherwise, you are welcome to just watch the Abhisheka and enjoy it. Om Atma Om Shri Mahaganapate Namaha यतास्थानं प्रतिष्ठापयामि क्षोभनार्थे क्षेमाय पुनरागमनाय च भगवाने ओम आत्मा त्वं गिरिजामतिः सहचराः प्राणा शरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः संचारपदयो प्रदक्षिणविधिः स्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तत्ततकिलं शंभो तवाराधनम् ओम श्री महादेवाय नमः ओम श्री महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः ओम श्री सरस्वती नमः ध्यायामि We shall follow the Purusha Sukta Samhita or the Upacharas. So we'll use Purusha Suktam for the Abhishekam itself. Om Sahasra Shirisha Purushaha Sahasraksha Sahasrapat Sabhumim Vishvato Vritva Atyatishtadashangulam Om Shri Mahadevaya Namah Om Shri Mahadevyai Namah Om Shri सरस्वती नमः ओम श्री सद्गुरुभ्यो नमः आवाहयामि Just give me 1 minute, let us position it correctly. Okay. Is it set up correctly? Shri Mahadevaya Namah Mahadevi Namah Shri Sadgurubhyo Namah Vahyami Om Sahasra Shirisha Purushah Sahasraksha Sahasrapat Sabhumim Vishvato Vritva Atyatishtad Dashangulam Om Shri Mahadevaya Namah Mahadevi Namah Shri Sarasvati Namah Sadgurubhyo Namah Avahyami Om पुरुष एवेदगम सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति ओम श्री महादेवाय नमः श्री महादेव्यै नमः श्री सद्गुरुभ्यो नमः श्री सरस्वत्यै नमः आसनम् रत्नसिंहासनम् समर्पयामि ओम एतावानस्य महिमा अतो जायागश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं विवि ओम श्री महादेवाय नमः महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः पादयोः पाद्यं समर्पयामि त्रिपादूर्द्वौ दैत्पुरुषः पादोऽस्येह भवात् पुनः
ततो विश्वं यक्रामत् साशनानशने अभि ओम श्री महादेवाय नमः ओम श्री महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः ओम श्री सरस्वत्यै नमः स्तयोः अर्घ्यं नियोतनीयला अर्घ्यं समर्पयामि तस्मात् विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमतो पुरः ओम श्री महादेवाय नमः ओम श्री महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः ओम श्री सरस्वत्यै नमः मुखे आचमनीयं समर्पयामि यत् पुरुषेण हविषा देवा यज्ञमतन्वत संतोस्य सीदाज्यं ग्रीष्म इद्म शरद्धविः ओम श्री महादेवाय नमः ओम श्री महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः ओम श्री सरस्वत्यै नमः स्नपयामि ओम मा पोहिष्ठामयो भुवस्थान ऊर्जे ददादन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीर्व मातरः तस्मा अरंगमामवो यस्य क्षयाय जिन्वत आपो जनयताचनः गौरीमाय सलिला नितक्षद्येकपदी द्विपदी सा चतुष्पदी ष्टापदी भवपदी वोषी सहस्रा अक्षरा परमेव्यो मन् ओम अतात्मानम् अतात्मानम् शिवात्मानम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक संकाशम् त्रिनेत्रम् पंचवक्त्रकम् गंगाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवं शशांकांकं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयञ्च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिंगलजटाशिखामुद्योतधारिणं वृषस्कन्धसमारूढं उमादेहार्धधारिणं अमृतेनात्लतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणं एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्वोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्योतिष्ठेताम् कर्णयोरश्विनोतिष्ठेताम् ललाटे रुद्रस्तिष्ठन्तु मूर्ध्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायाम् वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयो शिवाशंकरो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बाहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वंगेषु सर्वा देवता यथास्थानं तिष्ठन्तु मां रक्षन्तु अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चंद्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथ्वी मे शरीरे श्रिता शरीरगं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा म आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि
पुनर्म आत्मा पुनरायुरागा आत् पुनः प्राण पुनराकूतमागा आत् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्थिष्टत्वमृतस्य गोपाः आराधितो मनुष्येस्त्वं सिद्धै देवासुराधिभिः आराधयामि भक्त्या त्वाम् अनुग्रहान् महेश्वरः अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्ठुप् छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुष स एषो रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ओम अग्निहोत्रात्मने अंगुष्टाभ्यां नमः दर्शपूर्णमास्यात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचायहं ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट् सर्वकृत्वात्मने अस्त्राय पठ भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् आपाताळनभस्थलान्तभुवन ब्रह्माण्ड आविस्फुरत् ज्योतिस्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोभिषिञ्चे क्षिवम् ब्रह्माण्डव्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे काला कपर्दा कलितशशिकलाश्चण्डकोदण्डहस्ताः रक्षा रुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्त प्रकटितविभवा न प्रयच्छन्तु सौख्यम् ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठरां ब्रह्मजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नूतिभिस्सीदसादनम् ॐ श्रीमहागणपतये नमः शञ्च मे मयश्च मे प्रियञ्च मेनु कामश्च मे कामश्च मे सौमनसश्च मे भद्रश्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातृश्च मे प्रसूश्च मे चीरश्च मे भयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मेन च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सोषा च मे सुदिनञ्च मे ॐ शान्तिश्शान्तिश्शान्तिः ॐ शान्तिश्शान्तिश्शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु दन्वने बाहुभ्यामुत ते नमः या तैषुः शिवतमा शिवं बभूव ते दनुः शिवा शरव्या या तवतया नो रुद्रमडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्तापि चाकषीः यामिषं गिरिशन्तहस्ते विवश्यस्तवे शिवाङ्गिरत्ततां कुरुमाहिगंसि पुरुषं जगद् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यता नः सर्वमिज्जगद यक्ष्मगं सुमना असद् अद्य वोचदधि वक्ता प्रथमो दैव्यो भिषग् अहीगश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः अतो यस्ताम्रो अरुण उत बभ्रुस्सु मङ्गलः ये चेमागुं रुद्र अभितो दिक्षुषा सहस्रशो वैशागुं हेळयीमहे असो यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् दृशन् उतैनं गोपूतानि सदृष्टो मृदयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च दन्वनस्वुपयोरात्नियोज्याम् याश्च देहस्तैषव पराता भगवो वप अवदत्यदनुस्त्वगं सहस्राक्षसदेषु दे ऋषीरिशल्याणां मुखा शिवो नः सुमना भव
विशल्यो बाणवागुमुत अनेशन्नस्येष आवुरस्य निषङ्गतिः याते हेतन्मीदृष्टमस्ते बभूव ते धनुः तयास्मान् विश्वतस्वम यक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नाथताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव दन्वने परितोन्दितरस्मान् विणक्तु विश्वतः अतो येषुस्तवारे अस्मन्निदेहितम् नमस्ते यस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्र नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो व्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्सस्पिञ्जराय त्वषीमते पतीनां पतये नमो नमो बभ्लुषाय विव्याधिनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्येत् जगदां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिता सपतये वृक्षाणां पतये नमो नमो त्रिनेजाण्याय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतशुदीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय दावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते स्थायूनां पतये नमो नमो परिचरायारण्यानां पतये नमो नमः श्रीकाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यप्रदन्तानां पतये नमो नमः उष्णीषिणे गिरिजराय कुलञ्चानां पतये नमो नमः इषुभद्भ्यो धन्वाविद्भ्यश्च वो नमो नमः आधन्वानेभ्यप्रजिदानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्भ्यश्च वो नमो नमः आसीनेभ्यश्चयानेभ्यश्च वो नमो नमः स्वपद् ्योजाकृद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमः उकटाभ्यस्त्रिगम्मदीभ्यश्च वो नमो नमो वृक्षेभ्यो वृत्सपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्याक्षुल्लगेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपदिभ्यश्च वो नमो नमः सेनाभ्यसेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुभृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः शनिभ्यश्च वो नमो नमश्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो क्षिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च नमो आशवे चाधिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः सोभ्याय च प्रतिसर्याय च नमो यां क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरता शूराय चावबिन्दते च नमो वर्मिणे च वरूतिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णे च वेच्छयुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय
ऋतुराय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च पदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवाय च नमस्तीर्त्याय च कुल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आता ्याय च लाद्याय च नमः षष्ट्याय सैन्याय च नमस्ति कत्याय च प्रवाह्याय च नम हिरण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय चय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोल यच नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषद्याय च नमोपगुरमाणाय च विघ्नते च नमः आच्छिदते च प्रक्षिदते च नमो वक्किरिकेभ्यो देवान् हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विशिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणां येषां पशूनां माभिर्मा रोमो येषां किञ्चनाममत् याते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिं यता नश्यमसद्विपदे ततुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्चमनुरायजे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकं मान उच्छन्तमुतमानक्षितम् मानो वदेतरम् मानस्तोके तनये मान आयुषि मानो दोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वदेर्हविष्वन्तो नमसा विधेमते आराते गोग्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो सुहेश्रुतङ्गीममुपहत्नुमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य परमे वृक्ष आयुधं निदाय सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीना मुखाकृति सहस्राणि सहस्रयो जने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अदि नीलग्रीवाशितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाशितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामतिपतयो विशिकासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पतां पतिरक्षय ऐलभृदायम्युदः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे एषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये ऐन्तरिक्षे ये दिवि ये शामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर् दश प्रतीचीर्ते यच्च नो द्वेष्टितं भोजं वे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वार्कमिव वन्दनान् नित्यो
यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवन विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन् वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा आ महेसौ मनसाय रुद्रमसुरन्धुवस्य अयम् एहस्तु भगवान् अयम् मे भगवत्तरः अयम् ते विश्वभेदेशतो यगुं शिवाभिमर्चनः एते सहस्रमयुतं पाशाद्रत्योमध्याय हन्ते यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओं नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिर्द्रो मा विशान्तकः नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णु सजोष सेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे देतिश्च मे क्रतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्तानि च मे परोगंषि च मे शरीराणि च मे दैष्ट्यञ्च म आधिपत्यञ्च मे मन्यश्च मे वामश्च मे मश्च मेऽम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धञ्च मे वृद्धश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसश्च मे त्विषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्य मानञ्च मे सोक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे मृद्धश्च मे सत्य क्लिप्तञ्च मे क्लिप्तश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे प्रवीणञ्च मे यन्ता च मे धृता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञा ञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मृतञ्च मे कृतञ्च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे सयञ्च मे सोषा च मे सुदिनञ्च मे ओच्च मे सोनृता च मे भयश्च मे रसश्च मे कृतञ्च मे मधु च मे सग्धिश्च मे सपेदिश्च मे कृशश्च मे वृष्टिश्च मे जैत्रञ्च म आद्भिद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षितिश्च मे कोयवाश्च मेऽन्नं च मे क्षुच्च मे व्रीहयश्च मे श्च मे आशाश्च मे तिलाश्च मे मुद्गाश्च मे गल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे वश्च मे श्यामाकाश्च मे निवाराश्च मे अश्मा च मे मृत्तिका च मे ैश्च मे पाश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुदश्च म औषधयश्च मे कृष्णपच्यञ्च मे कृष्णपच्यञ्च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पन्तां व्यक्तञ्च मे व्यक्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे रुदश्च मैमश्च मैतश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे
मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे दाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्रीणौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मार्ता च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगंसुश्च मे रश्मिश्च मे दाव्यश्च मेऽधिपतिश्च म अपागुंसुश्च मेऽन्तर्यामश्च मेन्द्रवायवश्च मे मैत्रावरुणश्च महाश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च महागृणयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृदुग्रहाश्च मे दिग्राह्याश्च मैन्द्राज्ञश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च महादि मे सावित्रश्च मे सारस्वतश्च मे भोष्णश्च मे पात्नी वदश्च मे हरियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे तिष्णीयाश्च मे सृष्ट मे चमसाश्च मे ग्रावाणश्च मे सुरवश्च मोपलवाश्च मे दिशमणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतवृश्च महाधवलीयश्च माग्नीध्रं च मे हविस्तानं च मे ग्रहाश्च मे सदश्च मे पुरोणाशाश्च मे पजसाश्च मे बुभुलश्च मे सुलाकारश्च मे अग्निश्च मे धर्मश्च मे अगश्च मे सूर्यश्च मे प्राणश्च मेश्वमेधश्च मे पृथिवी च मे ददिश्च मे ददिश्च मे दौश्च मे चक्रीरङ्गुलयौ यज्ञेन कल्पतामृच्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मृदुश्च मे व्रतं च मे होरात्रयोर्भृष्टा बृहद्वरन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दित्यवाच्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्यवाच्च मे तुर्योही च मे पष्टवाच्च मे पष्टोही च उक्षा च मे वशा च पर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् यक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे द्विश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षाविंशतिश्च मे त्रयस्त्रिंशश्च मे षट्यविंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे षाचत्वारिंशश्च मे वाचश्च प्रसवश्च चतुश्च सुवश्च मूर्धा च व्यष्टियश्चान्ताय भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञने बृहस्पतिर्धामधानिशतं त्रिशद्विश्वे देवासोक्तवाच पृथिवीमातर्मामाहिगंसे मदमनिष्ये मदजनिष्ये मदवक्ष्यामि मदवदिष्यामि देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवावन्तु शोभायै पितरो नमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवलिङ्गाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गक्य स्थापयति पाणिमन्त्रं पवित्रम्
सत्यो जातं प्रभव्यामि सत्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविगरनाय नमो बलविगरनाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविभ्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतय उमापतये पशुपतये नमो नमः रतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलं भूत्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुता जातं जायमानं जयत सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु कत् रुद्राय प्रचेतसे मीडष्टमाय तव्यसे वोचे मशन्तमगं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु ॐ हरर्णमः पार्वती पतये हर हर महादेव श्री सद्गुरुनाथ महाराज की जय ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तत्त्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायणं परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायण परः यच्च किञ्चिच्च तत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगं हृदयं चाप्यदोकम् अधो निश्चापितस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तुलं बत्याकोशसन्निभं तस्यान्ते शुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः सोग्रभुक्तिभजन् तिष्ठन्नाहारमजरकविः तिर्यगूर्ध्वमदच्छायीरश्मयस्तस्य सन्ततां सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिका अधियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ता विद्युल्लेखे भवासरा नीवारशुकवत्तन्वीपीतावासत्यनुपमा तस्याशिकाया मध्ये परमात्मा व्यवस्थितः
स ब्रह्म स शिव स हरिसेन्द्र सोक्षर परम ऋतगम सत्यम परम ब्रह्म पुरुषम कृष्ण पिंगलम ऊर्ध्वरेतम विरूपाक्षम विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ हिरण्यवर्णा आं हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं च धवे तोम आवह तोम आवह लक्ष्मीमनपगामिनीं यस्यां हिरण्यं बिन्देयं गामश्वं पुरुषाणाम् अश्वपूर्वां रथमध्यां हस्तिनादप्रभुदिनीं श्रियं देवीमुपह्वये श्रीर्वादेवी दुषतां तां सोऽस्मितां हिरण्यप्रकारा आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां नामिमुपह्वये श्रियं चन्द्रां च भासते आदित्यवर्णे तपसूदिस्तस्य पदानि तपसन्तु मायान्तराय प्रादुर्भूतोऽस्मिराश्चेस्मिन् कीर्तिमृद्यं अभूतिमसमृद्धिं च सर्वां निर्मितमे गृहात् कन्दद्वारां दुरादर्शां नित्यपुष्टां तरीषिणीम् ईश्वरीकं सर्वभूतानां तामिवाह्वये श्रियं मनसः कामभूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयिश्रीश्रयतां यशः आद्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करिणीं यस्यं पिङ्गलां पद्ममादिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं ोश्वान् विन्धेयं पुरुषानहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मनमोऽस्मि त्वत्पादपद्मं मयि सन्निधत्स्व महादेव्यै च विद्महे विष्णुपत्ये च धीमहि तन्नो लक्ष्मी प्रचोदयात् यत इन्द्रभयामहे ततो नो अभयङ्कृदे मघवञ्छक्दिदवतन्न ऊतये विद्विषो विमृदो जहि स्वस्तिदा विषस्पतिर्वृत्रः विमृदो वशी वृषेन्द्रः पुरये तु न स्वस्तिदा अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः
स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्तिनो बृहस्पतिर्ददातो आपान्तमन्युस्त्रिपलः प्रबर्मागुनिश्रिमि वाञ्छरुमागुं रचीषे सोमो विश्वान्यतसावनानि नार्वागिन्द्रं प्रतिमानानि देवुः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्टा सतश्च योनिमसतश्च विवह स्योना पृथ्विभवा नृत्तरा निवेशनी शर्म सप्रताः गन्धद्वारान् दुरादर्शान् नित्यपुष्टान्तरीषिणी ईश्वरी गुं सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो विष्णुमुखा वै देवाश्छन्दोभिरिमाल्लोकाननपजय्यमभ्यजयन् महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतो स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टे सोमानद्यस्वरणं कृणुहि ब्रह्मणस्पते कक्षीवन्तय्य औषिजम् शरीरं यज्ञशमलङ्कुसीदन्तस्मिन् सीदतु योऽस्मान् द्वेष्टे चरणं पवित्रं विततं पुराणयेन पूतस्तानि तेन पवित्रेण शुद्धेन पूता अतिपाहमरातिन्तरेम सजोषा इन्द्रसगणो मरुद्भिः सोमं पिबवृत्रहंशूर विद्वान् जय शत्रुगं रपमृदो नु तस्वाथा भयं कृणुहि विश्वतो नः सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूया सूर्योऽस्मान् द्वेष्टियञ्च वयं द्विष्मः आपोहिष्टामयो भुवस्तान ऊर्जे ददातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्ष्यया यजिन्वत आपो जनयताचनः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतम् तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये एप्सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोद्भ्यः यदपां क्रूरं यदमेद्यं यद शान्तं तदपगच्छतात् अत्याशनादतिपानाद्यच्च उग्रान् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आह्यवमर्शत् सोऽहम पापो विरजो निर्मुक्तो मुक्तकिल्बिषः नाकस्य पृष्ठमारुह्य गच्छेत् ब्रह्म स लोकताम् यच्छाप् सुवर्णस्य पुना त्वघमर्षणः इमं मे गङ्गे यमुने सरस्वति श्रुतुद्रिस्तोमगुं सचता परुष्णिया असिक्नियामरुद्भृते वितस्तयार्जीकीये शृणुह्या सुषोमया कृतं च सत्यं चाभिद्धा तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्या चन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमसौ सुवः यत्पृथिव्यागं रजस्वमान्तरिक्षे विरोदसि इमागस्तपापो वरुणः पुना त्वघमर्षणः पुनन्तु वसवः पुना तु वरुणः पुना त्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृताल्लोकादेश पृथ्योर्हिरण्मयम् द्यावा पृथिव्योर्हिरण्मयगं सर्गश्रुतगं सुवः स नः सुवः सगं शिशाधि आर्द्रज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुः विस्वाहा
अकार्यकार्यवर्णेस्तेनो ब्रूणः गुरुतल्पकः वरुणोपामघवर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागं रोदयस्व प्रवदन्ति धीराः आक्रामन्त समुद्रप्रथमे विधर्मन् जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत्सोमो वावृधे सोमान इन्दुः अणोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जतो तमक्रतुं पश्यति नमीशं सप्तः प्राणाः प्रभव सप्त इमे लोकाः अतः समुद्रा गिरयश्च सर्वे स्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृद्राणागस्वदितिर्वनानागुं सोमः पवित्रमत्येतिरेभन् अजामेकान् लोहित शुक्ल कृष्णां बह्वीं प्रजां जनयन्ति गुंसरूपाम् अजो ह्येको जुषमाणो नुषे तेजः आत्येनां भुक्तभोगाम् अजो ओन्यः हुंश शुचिषद्वसुरन्तरिक्षसद्दोता वेदिषदतिर्धुरोणसत् नृषद्वरसदृतसद्व्योम सदब्जा गोजा ऋतजा अत्रजा ऋतं बृहत् घृतं मिमिक्षिरे घृतमस्य यो निर्घृते श्रुतो घृतमुवस्य दाम अनुष्वदमावहमादयस्व स्वाहा कृतं वृषभवक्षि हव्यम् समुद्रा दूर्मिर्मधुमागुम् उधारदुपागुं शुना सममृतत्वमानट् घृतस्य नाम गुह्यं यदस्ति जिह्वा देवानाम् अमृतस्य नाभिः वयं नाम प्रभ्रवामा घृते नास्मिन् उपब्रह्मा शृणवच्छस्यमानं चतुःशृङ्गो वमीद् गौरयेतत् चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा भद्दो वृषभो रोरवीति महो देवो मर्त्यागुम् आविवेश त्रिधा हितं पणिभिर्गुह्यमानं गविदेवासो घृतमन्ववन्दन् इन्द्रयेकगुं सूर्ययेकं जजानवेनादेकगस्वदया निष्ठतक्षुः यो देवानां प्रथमं पुरस्ताद्विश्वादियो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानगुं सनो देवः शुभया स्मृत्या संयुनक्तो यस्मात् परन्ना परमस्ति किञ्चित् यस्मान्नाणीयो न ज्यायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवि तिष्ठद्येकस्ते नेदं पूर्णं पुरुषेण सर्वं न कर्मणा न प्रजयादनेन त्यागेनैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां विव्राजते तत्यतयो विशन्ति वेदांत विज्ञान सुनिश्चितार्ता सन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दह्रं विपापं परमेष्मभूतं यत्पुण्डरीकं पुरमद्य सद्गस्तं तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ अपैतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्यीयतागं रयिः सचता नश्य चीपतिः परं मृत्यो अनुपरेहि पन्थां यस्ते स्व इतनो देवयानात्
चक्षुष्मते शृण्वते ते ए ब्रवीमि मानः रजागं रीरिषो मोत भीरान् वातं प्राणं मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृच्चोऽस्त्रायतां पात्वघं हसो ज्योग्ध्यैवाजरामशीमहि अमुत्र भूय दधयध्यमस्य बृहस्पते अभिशस्तेरमुञ्चः प्रत्यौहतामश्विना मृत्युमस्मादेवानामग्ने भिषजा शशीभिः हरिगं हरन्तमनुयन्ति देवा विश्वस्येशानं वृषभं मतीनां ब्रह्म स्वरूपमनुमेदमाघादयनं मा विवधे विक्रमस्व शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुद्भाति मृत्युं तराम्यहम् मा छिदो मृत्यो मा वधीर्मा मे बलं विवृहो मा प्रमोषीः प्रजां मा मेरीरिष आयुरुग्रनृचक्षसन्त्वा हविषा विधेम मानो महान्तमुतमानो अर्भकं मा न उक्षं तमुतमान उक्षितम् मानो वधि पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधिर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु भयग्स्यामप्रतयोरयीणाम् स्वस्तिधा विशस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुर एतुनः स्वस्तिदा अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् एते सहस्र कम्पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा त्वया जुष्टानुदमान् बृहद्वतेम विदते सुवीराः त्वया जुष्ट ऋषिर्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां मैन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उभावा दत्तां पुष्करस्रज अप्सरासु चया वर्तेषु चयन्मनः देवीं मेधा सरस्वती सा मां मेधा सुरभिर्जुषदा विस्वाहा आमां मेधा सुरभिर्विश्वरूपा न जगती जगम्याम् ऊर्जस्वती पयसा पिन्वमाना सा मां मेधा सुप्रतीका जुषन्ताम् मयि मेधां मयि प्रजां मयि यज्ञस्तेजो ददातु मयि मेधा मयि प्रजां मयीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो ब्राजो ददातु मातृकायै च विद्महे महासरस्वत्यै च धीमहि प्रचोदयात् ॐ शान्ति शान्ति शान्तिः जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन् दुरितात्यग्निः
तामग्निवर्णान्तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवतो कायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यपिता तनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेव परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीढ्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ शन्नामित्र शम्भरुणः श्रीराम 1 minute we have a little extra time so let us do the Shiva Sankalpa please so can I just request the first 10 and the last 10 verses of Shiva Sankalpa so maybe Shiva can do the first 10 and then Anant can do the last 10 of Shiva Sankalpa so we will do the Shiva Sankalpa Sukta and then we will conclude with Panchashanti we'll just do the Alankara maybe we can do all the 30 as well so just do all the 30 so we can have Shiva Bala and Anant do the break it up and then do it a little fast and we'll end with Panchashanti. So we'll do the Alankara right now and then we will have the Ashtotra. Please start. Ye nedam bhotam bhavanam bhavishyat parigrihetam amritena sarvam yena yajnastrayate saptah tatanme manas shiva sankalpamasto येन कर्माणि प्रचरन्ति धीरायत वाचा मनसा चारुयन्ते यत्सम्मितमनुसंयन्ते प्राणिनस्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसमनेशेन यज्ञे कृण्वन्ति विदते सुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च यज्ज्योतिरन्तरमृतं प्रजासो यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुशारदिरश्वानि वयन्मनुष्यान्ने नीयते भेषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरं जवेष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रचः समयजोगं श्रियस्मिन् प्रतिष्ठिता रतनाभाविवाराः यस्मिग्गश्चित्तगं सर्वमतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्टं त्रिशतगं सुवीरं यज्ञस्य गुह्यं नवनाभमायम् दश पञ्चत्रिगं शतं यत्परञ्च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुत इति दैवं तद् सुप्तस्य तदैवैते दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ये नेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः
तदेवाग्नेस्तमसो ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु ये नद्याः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसंकल्पमस्तु ये मनोहृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु दशशतसहस्रञ्चायुतञ्च नियुतञ्च प्रयुतञ्चाद्भुतञ्च न्यर्बुदञ्च समुद्रश्च मध्यञ्चान्तश्च परार्धश्च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादशशतगुं सहस्रमयुतन्यर्बुदञ्च ते अग्निचित्तेष्टकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येदं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणत इन्दुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराच्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्म तत्परात् परतो हरिः यत्परात् परतो धीशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामातर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओंकारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्मात् सम्बाहुभ्यां नमति सम्पतत्रैर्द्यावा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणानां तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानोऽवधेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिशस्तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेम ते तन्मे मनः शिवसङ्कल्पमस्तु ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरे तम्बिरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे वोचे मशन्तमगं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु
ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसे मतस्वरुचो वेन आवह स बुध्निया उपमा अस्य विष्टा सतश्चयो निमसतश्च विवस्तन्मे मनः शिवसंकल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधे मतन्मे मनः शिवसंकल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिशयस्य देवाः यस्य छाया मृतयस्य मृत्युः कस्मै देवाय हविषा विधे मतन्मे मनः शिवसंकल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसंकल्पमस्तु गन्धद्वारान्दुराधर्षा नित्यपुष्टाङ्करीषिणीम् ईश्वरेकं सर्वभूतानान्तामिहोपह्वये श्रियन्तन्मे मनः शिवसङ्कल्पमस्तु य इदगं शिवसङ्कल्पगं सदाध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ शन्ना मित्रः शं वरुणः शन्ना भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवद तद्भक्तारमवद अवद माम् अवद भक्तारम् ॐ शान्ति शान्ति शान्तिः शन्ना मित्रः शं वरुणः शन्ना भवत्पर्यमा शन्न इन्द्र बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वाय त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावेद् तद्वक्तारमावेद् आवेन्माम् आवेद् वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ सहनावतु सहनोभुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ नमो वाचेय चोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नम मन्त्रगद्यो मन्त्रपदिभ्यो मामामृषय मन्त्रकुता मन्त्रपदयः परा दुर्माहं ऋषीन्मन्त्रकुता मन्त्रपदीन्परादां वैश्वदेवीं वाचमुद्यासकं शिवापदस्थां जुष्टां देवेभ्य शर्म मेद्यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति गोदं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माहमिदमुपस्तरणमुपस्तरणमुपस्तरणं प्रजाये पशूनां भूयादुपस्तरणमहं प्रजाये पशूनां भूया सम्प्राणापानावच्चोर्मापातं प्राणापानो मामाहातिष्ठं मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदीं देवेभ्यो वाचमुद्यासकं शस्यो मनसे व्यस्तमादेवाबन्धुशोभायिदलो न मदन्त ॐ शान्ति शान्ति शान्तिः ॐ तच्छञ्जोरार्पणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादवेषजं शन्नोऽस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ नमः पार्वतीपतये देव श्री सद्गुरुनाथ महाराज की ओके हरि ओम ॐ सप्तास्यासन् परिदयः त्रिसप्त समिदः देवायद्यज्ञं तन्वानाः अबध्नन्
ओम सप्तास्यासन वरिदयः त्रिसप्त समिदक्ताः देवायद्यज्ञं तन्वानाः अबद्धन पुरुषं पशुं ओम श्री महादेवाय नमः महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः ओम श्री सरस्वत्यै नमः वस्त्रं समर्पयामि ओम तै यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्त साद्यर्षयश्च ओम श्री महादेवाय नमः महादेव्यै नमः ओम श्री सद्गुरुभ्यो नमः श्री सरस्वत्यै नमः उपवीत आभरणं समर्पयामि तस्मात् यज्ञात् सर्वहुतः समृतं वृषदाज्यं पशुगस्ताश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ॐ श्री महादेवाय नमः महादेव्यै नमः सद्गुरुभ्यो नमः ॐ सरस्वत्यै नमः दिव्यपरिमलगन्धान् धारयामि यन्दस्योपरि हरिद्रा कुङ्कुमं समर्पयामि तस्मात् यज्ञात् सर्वहुतः ऋतः सामानिजग्निरे चन्दागुंस्यग्निरे तस्मात् यजुस्तस्माद्जायत ॐ श्री महादेवाय नमः महादेव्यै नमः श्री सरस्वत्यै नमः श्री सद्गुरुभ्यो नमः अलङ्कारार्थे अक्षतान् समर्पयामि तस्मादश्वाजायन्त एकेचोभयादतः गावोहजग्निरे तस्मात् तस्माज्जाता अजावयः ओम श्री महादेवाय नमः श्री महादेव्यै नमः श्री सरस्वत्यै नमः श्री सद्गुरुभ्यो नमः पुष्पं समर्पयामि पुष्पाणि च पूजयामि सो वी विल डू द शिवा अर्चना फॉलोड बाय श्री गुरुदेव्स अष्टोत्तर शतनामावली अर्चना सो वी विल जस्ट गेट सेट अप फॉर अ मिनट श्याम वेयर इज ही ओ ही इज नॉट इन ओके वी विल कंटिन्यू देन Okay. You want to do Shiva? Huh? Okay, then, yeah. बिल्वं शिवार्पणम् ओम शिवाय नमः ओम महेश्वराय नमः ओम शंभवे नमः ओम पिनाकिने नमः ओम शशिशेखराय नमः ओम वामदेवाय नमः ओम विरूपाक्षाय नमः ओम कपर्दिने नमः ओम नीललोहिताय नमः ओम शंकराय नमः ओम शूलपाणये नमः ओम खड्वांगिने नमः ओम विष्णुवल्लभाय नमः ओम श्रीविष्टाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम शर्वाय नमः ओम त्रिलोकेशाय नमः ओम श्रीकंठाय नमः ओम शिवाप्रियाय नमः ओम उग्राय नमः ओम कपालिने नमः ओम कामारये नमः ओम अंधकासुरसूदनाय नमः ओम गंगाधराय नमः ओम ललाटाक्षाय नमः ओम कालकालाय नमः ओम कृपानिधये नमः ओम भीमाय नमः ओम परशुभस्ताय नमः ओम मृगपाणये नमः ओम जटाधराय नमः ओम कैलासवासिने नमः ओम कवचिने नमः ओम कठोराय नमः ओम त्रिपुरांतकाय नमः ओम वृषांकाय नमः ओम शभारूढाय नमः ओम भस्मोद्धूलित विग्रहाय नमः ओम सामप्रियाय नमः ओम स्वरमयाय नमः ओम त्रयीमूर्तये नमः ओम मनीश्वराय नमः ओम सर्वज्ञाय नमः ओम परमात्मने नमः ओम सोम सूर्याभिलोचनाय नमः ओम हविषे नमः ओम यज्ञमयाय नमः ओम सोमाय नमः ओम पंचवक्त्राय नमः ओम सदाशिवाय नमः ओम विश्वेश्वराय नमः ओम वीरभद्राय नमः ओम गणनाथाय नमः ओम प्रजापतये नमः ओम हिरण्यरेतसे नमः ओम दुर्दर्शाय नमः ओम गिरीशाय नमः ओम गिरीशाय नमः ओम अनघाय नमः ओम भुजंगभूषणाय नमः ओम भर्गाय नमः ओम गिरिधन्वने नमः ओम गिरिप्रियाय नमः ओम कृतिवासिने नमः ओम पुराराधये नमः ओम भगवते नमः ओम प्रमदादिपाय नमः ओम मृत्युंजयाय नमः ओम सूक्ष्मतरंगे नमः ओम जगद्व्यापिने नमः ओम जगद्गुरवे नमः ओम व्योमकेशाय नमः ओम महासेनजनकाय नमः ओम चालविक्रमाय नमः ओम रुद्राय नमः ओम भूतपतये नमः ओम स्थानवे नमः ओम महिर्बुद्ध्याय नमः ओम दिगंबराय नमः
ओम अष्टमूर्तये नमः ओम अनेकात्मने नमः ओम सात्विकाय नमः ओम शुद्ध विग्रहाय नमः ओम शाश्वताय नमः ओम खंडपरशवे नमः ओम अजाय नमः ओम पाशविमोचकाय नमः ओम मृळाय नमः ओम पशुपतये नमः ओम देवाय नमः ओम महादेवाय नमः ओम अव्ययाय नमः ओम हरये नमः ओम भगनेत्रपदे नमः ओम अव्यक्ताय नमः ओम दक्षाद्वरहराय नमः ओम हराय नमः ओम पूषदन्तपदे नमः ओम अव्यग्राय नमः ओम सहस्राक्षाय नमः ओम सहस्रपदये नमः ओम अपवर्गप्रदाय नमः ओम अनन्ताय नमः ओम तारकाय नमः ओम परमेश्वराय नमः ओम श्री सदाशिवाय नमः ओम श्री चिन्मय सोमनाथाय नमः सो वी विल जस्ट गेट सेट फॉर आवर गुरुदेव दर्शना व्हिच वी विल रीड बाय वन ऑफ आवर बालविया चिल्ड्रन सो पाटुकास ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परम ब्रह्म तस्मै श्रीगुरवे नमः चिन्मयं व्यापि यत् सर्वं त्रैलोक्यं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः ओम मने ॐ अजाय नमः ॐ अव्ययाय नमः ॐ अविनाशिने नमः ॐ अचिन्त्याय नमः ॐ अप्रमेयाय नमः ॐ अद्वितीयाय नमः ॐ अनिकेताय नमः ॐ अनुशासनप्रियाय नमः ॐ अन्तःसाक्षिने नमः ॐ अन्तर्यामिने नमः ॐ आनन्दाय नमः ॐ आत्मस्वरूपाय नमः ओम आंग्ल भाषा विदुत्तमाय नमः ओम ईश्वराय नमः ओम उदार हृदयाय नमः ओम उत्साह हृदयकाय नमः ओम एकस्मै नमः ओम ओंकार विदे नमः ओम करुणा सागराय नमः ओम कर्म परायणाय नमः ओम कालातीताय नमः ओम कैवल्य स्वरूपाय नमः ओम कृतात्मने नमः ओम कृतकृत्याय नमः ओम गीता ज्ञान यज्ञ प्रचारकाय नमः ओम गुरवे नमः ओम गुणातीताय नमः ओम ग्रंथकृते नमः ओम चिन्मयाय नमः ओम चिन्न संशयाय नमः ओम जगदात्मने नमः ओम जगत्साक्षिने नमः ओम जनप्रियाय नमः ओम जितेन्द्रियाय नमः ओम जीव ब्रह्मैक्य विदे नमः ओम जीवन मुक्ताय नमः ओम जीर्ण मंदिरोद्धारकाय नमः ओम तपोवन शिष्याय नमः ओम तपस्विने नमः ओम पापनाशनाय नमः ओम तीर्थस्वरूपाय नमः ओम तेजस्विने नमः ओम देहातीताय नमः ओम द्वंद्वातीताय नमः ओम दृढनिश्चयाय नमः ओम धर्मसंस्थापकाय नमः ओम धीमते नमः ओम धीराय नमः ओम धैर्यप्रदाय नमः ओम नारायणाय नमः ओम निजानंदाय नमः ओम निरपेक्षाय नमः ओम निस्पृहाय नमः ओम निरुपमाय नमः ओम निर्विकल्पाय नमः ओम नित्याय नमः ओम निरंजनाय नमः ओम परमाय नमः ओम परब्रह्मणे नमः ओम पावनाय नमः ओम पावकाय नमः ओम पुरुषोत्तमाय नमः ओम प्रसन्नात्मने नमः ओम फलासक्तिरहिताय नमः ओम बहुभक्ताय नमः ओम बहुनिष्ठाय नमः ओम ब्रह्मनिष्ठाय नमः ओम ब्रह्मपराय नमः ओम भयनाशनाय नमः ओम भारतगौरवाय नमः ओम भूम्ने नमः ओम महावाक्योपदेशकाय नमः ओम महर्षये नमः ओम मधुरस्वभावाय नमः ओम मनोहराय नमः ओम महात्मने नमः ओम मेधाविने नमः ओम यतात्मने नमः ओम यज्ञकृते नमः ओम लोकप्रसिद्धाय नमः ओम वाग्विने नमः ओम विभवे नमः ओम विनोदप्रियाय नमः ओम विनयशीलाय नमः ओम वीतरागाय नमः ओम वेदांतवेद्याय नमः ओम शांताय ओम शांतिप्रदाय नमः ओम शास्त्रधारकाय नमः ओम शुद्धसत्त्वाय नमः ओम शुद्धिपारकाय नमः ओम श्रोत्रियाय नमः ओम सन्यासिने नमः ओम समबुद्धये नमः ओम सच्चिदानन्दाय नमः ओम सर्वहितचिन्तकाय नमः ओम सत्यसंकल्पाय नमः ओम संतुष्टाय नमः ओम साधुवे नमः ओम सुमनसे नमः ओम सुहृदये नमः ओम स्वयं ज्योतिषे नमः
ओम सिद्धप्रज्ञाय नमः ओम समाशीलाय नमः ओम ज्ञानमूर्तये नमः ओम ज्ञानयोगिने नमः ओम ज्ञानतृप्ताय नमः ओम नित्य शुद्ध बुद्ध मुक्त स्वरूपाय नमः ओम नित्य शुद्ध बुद्ध मुक्त स्वरूपाय नमः ओम श्री चिन्मय सद्गुरवे नमः ओम श्री चिन्मय सद्गुरवे नमः। Again, once again, thank you for everybody who's participated today. We will now have a short message by our Vedanta teacher our mentor, Sri Vijay Kumarji, who has been guiding us for many, many, many years in Virginia, at least. Vijayji, Hari Om. Hari Om. Can you hear me? Maybe I need this. Yes, Vijay Kumarji. We can hear you. Oh, okay. Thank you. Hari Om. Hari Om, everybody. All seekers of truth. My pranam, my namaskaram. Hari Om Swamiji. Everybody is looking here and there. Where is Swamiji? I know you will be looking. I'll tell you later. Where is he? It's a blessing to be here on this occasion. Because significance of the day already Sriji explained to you. And this month is special. It is called Purushottama Masa. Out of all 12 months. Both Lord Shiva and Lord Vishnu is present in all the pujas which we do today. They come together, especially this month. And the meaning of Rudra Abhishekam, elaborately read all the sustams, Chamagam, Rudram, all chantings, all mantras, is conveying that Shiva, there is nothing beyond. We know that Shiva is auspiciousness. We chanted Rudram and Chamagam. In Rudram, there is this word which is saying, Namo Jeshtaya Jakanishtaya Janamo Dundupyaya Janahananyaya Jam, meaning salutations to Shiva, which is the greatest and the smallest, which nurtures, also which annihilates, dissolves into himself, all the beings. And when we say Nama, Nama is reverse of mana. When mind goes outside, like Gurudev always says, world outside. World outside, we experience the world, it is mana. When the same mana becomes Nama, when it's going back to the source. Source meaning what? Our own consciousness. That's why I addressed everyone as seekers of truth in the beginning. Because we are all seeking that which made ourselves. That returning to our own, returning home. And when it goes in search of the source, what does it find actually? And we reach there. Nothing but Brahman. That I was falsely thinking that I have a limited entity and that I am. But at this moment, I am everything. And that's what we realize. And Puja, Abhishekam, and all this elaborately, and all the people who chanted my namaskaram to you, because you elevated all the minds, all the seekers' mind, to that realm. But the puja is physically done in Somnath outside. The Shivalinga is outside there. But one thing was happening. Shiva Manasa Puja, which was Shankara envisioned the COVID-19 way long back. He knew that COVID will come. How we know? That's why Shiva Manasa Puja, which we have to be trained our mind
to use our own equipments as worship, ego, the ahankara. And there is another saying, the abhishega water. Is what is the water? The tears which comes within from the devotee's eyes are the abhishega water. And the result of the knowledge which you gain from Guru Parampara, starting from Gurudev, all the way to Swami Dhirananda and all the teachers here. Because of that, we got Vairagya to this world and that to be used as padyam, washing the feet of the Lord. And each, I'm not going to each and every item. Every item is internal, if you really think. And these holidays, this time, everybody get together and we pray. What should be our prayer actually? Oh, Bhagawan, bless me. Yes, that is one prayer, I understood. But the prayer should be, you came in different ways to help me. What I am today is nothing but your grace and blessings. How the blessing can come in different ways? Every people around me, all the people, situations, experiences which I gained in this life is because for you came in different forms. That's what it is. I see the world with you in it every time. And that's the goal. And Bhagwan, you came in different ways to help me. And please provide me your continuous support, blessings, and give me an opportunity to serve the people who helped me and who did not help me also. To the whole world, let me give my best to them. And that is my goal. And that should be the goal of each seeker. And we do pranam to that supreme which is outside, which is inside me also. Whenever I say nama, I invoke my great feelings and that Brahman, which I cannot see. Adindriya Vishaya, we are going not going to Vedanta. Everybody is Vedanta students. So with that, I wish everyone, each and everyone, and my virtual pranams at your feet, everybody. Thank you, Hari Om. Thank you, Sri, for giving me an opportunity. Thank you, Hari Om. Vijayji, thank you so much. That was a stop. Yeah, the COVID era, a lot of technology is involved. So, JT, thank you so much. This is a wonderful concluding message. And we are very grateful to all of you who are participating here today. I have one request for you, since this is not, you're not able to be here physically. Very happy that you could all participate in the program. And I'm glad you all took the group Sankalpa. And may Bhagwan's grace be on all of you. If you would like to make a donation today, you know, you are welcome to. You cannot come physically and do it. The facility is closed, but please feel free to go to the website. Dinesh is projecting the thing, the information, so you can go in and make any offering you would like. And as you all know, this is the end of the year, so any donation you make will be tax deductible and you can get the benefit as well. So. And you can also benefit from the virtual prasad. We cannot, Shyam was very, very particular about giving prasad to everybody, but unfortunately that is not possible. So, you know, we will do the, we conclude with a dupam, deepam, naivedyam here. And as stated in the Shiva Sankalpa, you can mentally take the naivedyam as well and enjoy that on behalf of all of us. I do want to thank not just all of you who joined, but our Veda team who have very beautifully led us through this chanting. So thank you very much again to all those who participated in the chanting and led that so beautifully, especially some of the children. So with that, we will do the concluding thing. Shyam will conclude the puja. Om.
audio, you can actually chant as well. Put on the other mute. God, this thing is switching, this thing is so difficult. Okay, it's off the, yeah, it's off the headset. Okay, you can hear, you know. Om Dasham Gangulam Dupam Sugandham Sumanoharam Agreyas Sarva Devana Dupo Yam Pratishyatam Yat Purusham Vidatuhu Kadira Vikalpayan Kamchimatyakau Bahu Ka Guru Pada Vuchyete Durasi Durvam Durvantam Durvatam Yosman Durvitam Durvayam Vayam Durvamastvam Devanam Asi Om Shri Mahadevaya Namah Mahadevye Namah Om Shri Sadgurubhyo Namah Om Shri Sarasvatyai Namah Dupam Agrapayami Deepam Brahmanasya mukamasit ahura janyakritah Guru tadasya yadvaishyah padhyadum shudro ajayata Sadyam trivatya sanyaktam vandhinayojitam maya Gruhana mangalam deepam trailokatibhyapaha Uddeepyasvajataviro pagnan nidaritim mama Pashugasya matyamavah jaivanan chadisho disha Mano Higamsi Jatavi Dogamashvam Purusham Jagad Avipradakna Agahishriya Ma Paripataya Om Shri Mahadevaya Namah Mahadevyai Namah Om Shri Sadgurubhyo Namah Om Shri Sarasvatyai Namah Deepam Krapayami Om Bhargava Swaha Tat Savitra Varinyam Bhargava Devasya Dhimahi Deva Yuvana Prachodayat Satyam Tatyena Parishan Chana Kama Dhyanam Smarami Amritam Stu Chandrama Manaso Jatah Chakshu Suryo Ajayatam Kadindras Charnischa Pranat Vayura Jayata Nabhya Asi Dantariksham Shirshna Udhyav Samavattata Padbhyambu Mirtishashrotraat Tata Loka Gamma Kalpayan. Balim Harami, Nana Vita Bhakshan Samar Payami, Nana Vita Kalani Samar Payami, Madhe Madhe Swadudakam Samar Payami, Hasta Prakshalanam Samar Payami, Pada Prakshalanam Samar Payami, Mukhe Achmani and Samar Payami, Karo Kirtanam, Om Prana Iswaha, Mapana Iswaha, Gana Iswaha, Madana Iswaha, Samana Iswaha, Om Brahmani Iswaha, Adityambika Vishnu Gananatha Sahita, Sri Ganga Sameta, Chinmaya Somanatha Swamine Namaha, Nana Vidha Parani Samarpayami, Nana Vidha Bhakshani Samarpayami, Madhe Madhe Swadudakam Samarpayami, Hasta Prakshalanam Samarpayami, Pada Prakshalanam Samarpayami, Mukhe Achmaniyam Samarpayami, Om Annapurne Sada Apurne Shankara Pranavallabhe Jnana Vairagya Siddhartham Bhikshan Dehi Cha Parvati Matame Parvati Devi Pita Devo Maheshwarah Bandhavah Shubhaktascha Swadesho Bhuvanatrayam Brahmarpanam Brahmahavihi Brahmagnau Brahmanahutam Brahmaiva Tena Gantavyam Brahma Karma Samadhina Om Shri Mahadevaya Namah Mahadevyai Namah Om Shri Sadgurubhyo Namah Om Shri Sarasvatyai Namah Nana Vidha Nivedyam Kadali Palam Naranga Palam Drakshe Palam Samarpayami Pugi Pala Samayuktam Nagavalli Dalairyutam Karpura Churna Siyuktam Tambulam Pratigrihyatam Om Shri Mahadevaya Mahadevyai Namah Om Shri Sadgurubhyo Namah Om Shri Sarasvatyai Namah Karpura Tambulam Samarpayami Mangala Arati, we will conclude with the Arati now. So if anybody is doing puja at home, you can do the Arati as well. Vedahametam purusham mahantam adityavarnam tamasastu pare sarvani rupani vishadityadirah namani kritva vivadhaniyadase om natat
ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकालाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः बहुक्वै बह्वश्वायै बह्वजाविकायै बहुव्रीह्यवायै बहुमाशतिलायै बहुहिरण्यायै बहुहस्तिकायै बहुदासपूरुषायै रैमत्यै पुष्टिमत्यै बहुरायस्पोषायै राजास्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणि नमोऽस्तु ते अतत्र सूर्यो भातिरचन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वम् तस्य भासा सर्वमिदं विभाति यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ श्रीमहादेवाय नमः महादेव्यै नमः श्रीसद्गुरुभ्यो नमः श्रीसरस्वत्यै नमः वेदोक्तमन्त्रपुष्पमन्त्रनीराजनं समर्पयामि ॐ हर the COVID era, we have to point to the camera. Please take the arati. Right. If you have a petal, you can take that in your hand right now as we do the mantra pushpam. ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति ॐ श्री महादेवाय नमः महादेव्यै नमः श्री सर् सद्गुरुभ्यो नमः श्री सरस्वत्यै नमः वेदोक्तमन्त्रपुष्पं समर्पयामि स्वर्णपुष्पं समर्पयामि छत्रचामर आदि समस्त उपचारान् मानसिक उपचारान् समर्पयामि ॐ यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि त्वं प्रसीद परमेश्वर परमेश्वरी अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर रक्ष रक्ष महेश्वरी प्रदक्षिण नमस्कारान् समर्पयामि अनायासेन मरणं विना सैन्येन जीवनं देहि मे कृपया शम्भो त्वयि भक्तिमचञ्चलां ॐ रोगादिदारिद्र्यपापक्षुतपमृत्यवः भयशोकमनस्तापाः नश्यन्तु मम सर्वदा मनोरथान् प्रार्थयामि मनोरथान् प्रार्थयामि ॐ करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितम् अभीतं वा सर्वमेतत्क्षमस्व जय जय करुणाब्दे महादेव शम्भो जय जय करुणाब्दे सर्वात्मक सर्वश्री परमेश्वर प्रज्ञातु So thank you everybody for joining. We will
form our concluding puja here, but meanwhile, once again, on behalf of the entire Chinmaya Somnath family, I thank you all for joining today on this auspicious day, and hopefully we will see you. We have a couple of really important programs coming up, primarily Swami Dhirananda's Jnana Yajna on chapter 2, the verses from chapter 2. So please tune in to those verses when we when we are having this. This is from 26th to 30th. It will be online. Every one of you can join. Please spread the word to your friends. And we hope to see a lot of you back there. And also, we have a beautiful January 1st puja led by children, all virtual. So please plan to attend that. And of course, we have our one of our follow-up annual fundraisers on December 12th, which will be projected. Again, online event. So please feel free to come. You don't really have to make any donation. You can just come and participate in the beautiful bhajans and enjoy the message by Swamiji. We do have an online auction also that is going on. The information is projected here as well as on the website. So you can participate as you see fit there. I don't think there are any other announcements. With that, Shyam, you want to say something? Ashutosh? Wish everybody. Hello everybody, this is Ashutosh, and thank you everybody for joining us. It was wonderful experience today, and you know, sitting at home, what a divine experience, right? So this technology, obviously we have to thank them, but certainly because of the Shiva, because of the Lord Somnath, we are all enjoying. So please have a wonderful day ahead, and thank you for joining us today. Thank you. We're tuning off. Hari Om. Thank you. Once again, happy Kartika Purnima and the rest of the Thanksgiving weekend. Thank you. Hari Om. Dinesh, you can disconnect the line. Thank you, Pa. Those who are the core team can just stay back for a second. You can, and we'll see you all back.